तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य नमो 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 तस्य भगवतो अरहतो सम्मा सम्बुद्धस्य बुद्धं शरणं गच्छामि बुद्धं शरणं गच्छामि धम्मं शरणं गच्छामि धम्मं शरणं गच्छामि संघं शरणं गच्छामि संघं शरणं गच्छामि द्वितीयंपि बुद्धं शरणं गच्छामि द्वितीयं तु बुद्धं शरणं गच्छामि द्वितीयंपि धम्मं शरणं गच्छामि द्वितीयं संघं शरणं गच्छामि द्वितीयंपि संघं शरणं गच्छामि द्वितीयं तु संघं शरणं गच्छामि तृतीयंपि बुद्धं शरणं गच्छामि तृतीयं तु बुद्धं शरणं गच्छामि तृतीयंपि धम्मं शरणं गच्छामि तृतीयं तु बुद्धं शरणं गच्छामि तृतीयंपि संघं शरणं गच्छामि तृतीयं